भारतस्य G20 समूहस्य अध्यक्षतायाः समापनात् प्राक् आयोक्ष्यमाणे सम्मेलने प्रधानमन्त्रिणा नरेन्द्रमोदिनः अध्यक्षता। अद्य G20 समूहदेशानां नेतॄणाम् अन्तर्जालाधृतं शिखरसम्मेलनं सम्बोधयेत्। सम्मेलने नवदिल्ल्यां कृतस्य घोषणापत्रस्य प्रभावं वैश्विकसमाह्वानं च अधिकृत्य भवेत् चर्चा। राजस्थाने आयोक्ष्यमाणं निर्वाचनम् उद्दिश्य प्रधानमन्त्रिणः प्रचण्डप्रचारः। अद्य डूंगरपुर भीलवाड़ा स्थलयोः सम्बोधयेत् जनसभाः। राजस्थाने अद्य अमित शाहस्य जेपी नड्डायाः अपि जनसभा सम्बोधनकार्यक्रमः। कांग्रेस दलेन अपि समाचर्यते सजवं तत्र प्रचारः। मल्लिकार्जुन खड़गेः, राहुल गान्धिः, प्रियंका गान्धिः, अशोक गहलोतः अथ अनेके वरिष्ठनेतारः अनुदिनं सन्ति संलग्नाः प्रचारे। तेलंगाना विधानसभा निर्वाचनाय सकलदलानां प्रचाराभियानम्। भाजपा कांग्रेस बीआरएस दलानि समेत्य अनेकेषां दलानां वरिष्ठाः नेतारः मतदातॄन् आकृष्टुं सन्ति प्रयतमानाः। राष्ट्रपतिः अद्य सम्बलपुरे ब्रह्मकुमारी द्वारा आयोजितस्य राष्ट्रीय शिक्षाभियानस्य नवभारताय नवा शिक्षा इत्येतस्य समाचरेत् शुभारम्भम्। पट्टपर्तिस्थले श्री सत्यसाई इंस्टीट्यूट ऑफ हायर लर्निंग इत्येतस्य 42तमे दीक्षांत समारोहे समाचरेत् सहभागितां राष्ट्रपतिः। क्रीडावार्तायां 2026 फीफा विश्वचषकप्रतियोगितायाः निर्णायकचक्रस्य समूहस्य इत्येतस्य द्वितीयचरणात्मके द्वन्द्वे भारतस्य पराजयः। कतरदेशेन भारतं 0 विरुध्य गोलकत्रयेण पराभूय अर्जितः जयः। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विशदय। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायाम् अद्य G20 समूहदेशानां नेतॄणाम् आभासीयमाध्यमेन शिखरसम्मेलनम् आयोज्यते। अस्मिन् विषये G20 शेर्पा अमिताभकान्तः पत्रकारैः समं वार्तां कृतवान्। G20 इत्यस्य घोषणापत्रे पूर्वमेव 5,200 बिन्दुषु सहमतिः आसीत्। अतः प्रगतिं चर्चार्थम् एतत् आभासीयसम्मेलनं भवति। अमिताभकान्तः उक्तवान् यत् प्रधानमन्त्री प्रायः सार्धद्विमासेषु द्वितीयवारम् आभासीयसम्मेलनं सम्बोधयेत्, येन स्पष्टः भवति यत् प्रधानमन्त्री G20 नेतृत्वोद्घोषणाय गभीरः अस्ति। Focused on implementation of the leaders' declaration and all our ministries. We've held several rounds of meetings with our ministries to pursue action on all the leaders' declaration, and on a vast range of areas. Declaration has been taken both domestically and internationally. This virtual summit will be the second time the Prime Minister will be hosting the leaders of the G20 within a span of just over 2.5 months. This is something very rare and rather exceptional. राजस्थान विधानसभा निर्वाचनेभ्यः मतदानात् प्राक् प्रदेशे कांग्रेस दलं, भाजपा दलं च समेत्य अन्येषामपि दलानां वरिष्ठाः नेतारः सजवं प्रचारं समाचरन्ति। प्रचारं समाचरन् प्रतिदिनं स्वीयं दलं सुदृढं कुर्वन् प्रधानमन्त्री नरेन्द्र मोदी अद्य राज्ये अपि जनसभाद्वयं सम्बोधयिष्यति। तत्र सर्वादौ प्रधानमन्त्री डूंगरपुर जनपदस्य सागवाड़ा स्थले जनसभां सम्बोधयेत्। ततः अनन्तरं सः भीलवाड़ा स्थलस्य कोटडी क्षेत्रे भाजपादलस्य प्रत्याशी समर्थने प्रचारं कुर्यात्। अवधेयं यत् राजस्थानस्य सर्वेषु 200 आसनेषु एकस्मिन्नेव चरणे नवम्बर मासस्य 25 दिनाङ्के मतदानम् अनुष्ठास्यते। राजस्थानस्य करौली क्षेत्रे प्रधानमन्त्री नरेन्द्र मोदी जनसभायाम् उक्तवान् यत् राजस्थानस्य जनाः कांग्रेस दलस्य मिथ्यायाः सतर्काः स्युः। प्रधानमन्त्री उक्तवान् यत् कांग्रेस दलं केवलम् असत्य समाश्वासनानि एव आलपति।
मैं आपको एक और गारंटी दूंगा, 3 दिसंबर के बाद राजस्थान भाजपा सरकार कांग्रेस की महंगाई पर कड़ा प्रहार करेगी। जो पेट्रोल अभी राजस्थान के लोगों को 108, 109 रुपये तक में लेना पड़ता है, उसके दाम की समीक्षा की जाएगी। भाजपा की सच्ची गारंटी के आगे कांग्रेस के झूठे वायदे कहीं टिक नहीं पाएंगे। इसलिए आज पूरा राजस्थान कह रहा है, 3 दिसंबर कांग्रेस छुमंतर। केन्द्रीय गृहमन्त्री भाजपेति दलस्य वरिष्ठः नेता अमित शाह अपि राजस्थाने दलसमर्थने सजवं प्रचारं समाचरति। अमित शाह अद्य राज्ये 3 विशालजनसभाः सम्बोधयेत्। अमित शाह तत्र सर्वादौ पालीस्थलस्य जैतारण विधानसभाक्षेत्रे जनान् सम्बोधयेत्। ततः अनन्तरं च सः जालोर विधानसभाक्षेत्रे स्वदलपक्षे जनसमर्थनाय प्रचारं कुर्यात्। मध्याह्नानन्तरम् अमित शाह रानीवाड़ा विधानसभाक्षेत्रे विशालजनसभां सम्बोधयेत्। तत्रैव अमित शाह गतदिने राजस्थानस्य सीकर जनपदस्य नीमकथाना क्षेत्रे निर्वाचनपरां जनसभां सम्बोधितवान्। अमित शाह गहलोत प्रशासनं कट्वालोचितवान्। तेन उक्तं यत् अनेन दलेन राजस्थानं भ्रष्टाचारस्य मुख्यस्थलं निर्मितम्। ये अशोक गहलोत सरकार जो है, इसने 5 साल में इतना इलीगल माइनिंग किया है, ये धरती माता की छाती छल्ली कर रहे हैं। और इलीगल माइनिंग में हजारों करोड़ का भ्रष्टाचार किया है। एक भगवान श्री कृष्ण की क्रीड़ा स्थली को इलीगल माइनिंग से बचाने के लिए महंत जी ने खुद अग्नि स्नान किया, फिर भी अशोक गहलोत की नींद नहीं खुलती। भारतीय जनता पार्टीति दलस्य राष्ट्रीय अध्यक्षः JP नड्डा अपि अद्य राजस्थाने निर्वाचनमुद्दिश्य प्रचारं करिष्यति। नड्डा अद्य राज्ये जनसभाद्वयं सम्बोधयेत्। सर्वादौ JP नड्डा सीकरस्य दन्तारामगढे दलस्य प्रत्याशी समर्थने प्रचारं करिष्यति। ततः परं सः दौसास्थले दलसमर्थनार्थं जनसभां सम्बोधयिष्यति। तेलंगाना विधानसभा निर्वाचनार्थं सर्वाणि अपि दलानि पूर्णबलेन प्रचारं कुर्वन्ति। भाजपा कांग्रेस BRS दलानां मुख्यनेतारः राज्ये अनारतं जनसभाः समाचरन्ति। तत्र राज्ये विधानसभा निर्वाचनार्थं नवम्बर मासस्य 30 दिनाङ्के मतदानं भविष्यति। अतः प्रचाराय प्रायः सप्ताहमात्रमेव अवशिष्टमस्ति। सर्वेषामपि प्रमुखराजनीतिकदलानां शीर्षनेतारः राज्ये प्रतिस्थलं प्रचारं कुर्वन्तः सन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मु अद्य सम्बलपुरे ब्रह्मकुमारीज़ इत्यनेन संस्थाने आयोक्ष्यमाणं राष्ट्रीय शिक्षा अभियानं नवभारताय नवशिक्षा इति कार्यक्रमम् उद्घाटयेत्। अनन्तरं राष्ट्रपतिः पुट्टपर्थी क्षेत्रस्य यात्रां कुर्यात्। तत्र राष्ट्रपतिवर्यः श्री सत्यसाई इन्स्टिट्यूट् ऑफ हायर लर्निंग इति संस्थानस्य 42तमे दीक्षान्तसमारोहे अपि उपस्थिता स्यात्। तावत् ह्यः आयोजिते कार्यक्रमे राष्ट्रपतिना ओडिशा राज्यस्य बादाम पहाड़स्थले 3 नूतनरेलयानेभ्यः हरितपताका प्रदर्शिता। सममेव राष्ट्रपतिना तत्र बादाम पहाड़ रेलस्थानकस्य पुनर्विकासाय आधारशिलापि स्थापिता आसीत्। उत्तर कोरिया देशस्य गुप्तोपग्रह प्रक्षेपणानन्तरं दक्षिण कोरिया जापान देशाभ्याम् आपत्सञ्चेतना प्रकाशिता अस्ति। देशद्वयेन आशंका प्रकटिता यत् एतस्य उपग्रहस्य कक्षायां स्थापनानन्तरं सम्भावितसमस्या समेधिता। जापानदेशेन J अलर्ट इत्येतस्यां प्रसारणप्रणाल्यां प्रकाशितं यत् उत्तर कोरिया देशेन एकः उपग्रहः प्रक्षेपितः अस्ति। यदि ओकिनावा इत्यस्य दक्षिणप्रान्तवासिभ्यः समस्यात्वेन भवितुं शक्यते। जापान देशस्य प्रधानमन्त्री फूमियो किशिदा इत्यस्य कार्यालयानुसारं टोक्यो नगरे उपग्रहस्य विध्वंसनपरः प्रत्युत्तरोपायः सज्जितः अस्ति। ध्येयं यत् मंगलवासरे प्रातः उत्तर कोरिया देशेन जापान देशस्य तटरक्षकः सूचितः आसीत् यत् सः नवम्बर मासस्य 22तः 63 दिनाङ्कमध्ये उपग्रहं प्रक्षेपयिष्यति। भारतस्य वरिष्ठः बिलियर्ड्स् इति
खेलविशेषक्रीडकः पङ्कजः अजवाणी 26तमं विश्वचषकं जितवान्। सः दोहा-नगरे क्रीडिताम् IBSF वर्ल्ड चैम्पियनशिप लॉन्ग अप इति एतां प्रतियोगितां विजितवान्। निर्णायकचक्रीये द्वन्द्वे पङ्कजः अजवाणी भारतस्य एव क्रीडकं सौरवं कोठाने पराभूय एतां सफलताम् अर्जितवत्। फीफा विश्वचषक प्रतियोगितायाः द्वितीय निर्णायकचक्रे कतरदलेन भारतीयदलं 0-3 इत्यङ्कैः पराजितं। कतरदलं स्पर्धायाः आरम्भे एव 1-0 अङ्कं प्राप्तवत्। द्वितीयार्धे अली इत्यनेन कतरदलाय गोलकं स्थापितवान्। कतरदलस्य द्वितीयचक्रे एषः अनवरतं द्वितीयः जयः अस्ति। बैडमिण्टन् क्रीडायाः भारतीयः उत्कृष्टक्रीडकः HS प्रणोयः चीनदेशस्य चाउ टिएन इत्येनं पराजितवान्। सः साक्षात् प्रतियोगितायां विजयेन सह चाइना मास्टर्स सुपर 750 बैडमिण्टन् प्रतियोगितायाः पुरुषैकलवर्गस्य द्वितीयचरणे प्रविष्टवान्। 31 वयोवर्षीयः प्रणोयः प्रथमचरणे विपक्षक्रीडकं 21-18, 22-20 इत्यङ्कैः पराजितवान् आसीत्। तत्रैव पुरुषयुगले सात्विकसाईराजः चिरागशेट्टिः इत्यनयोः शीर्षवरीयता प्राप्तयुगलं द्वितीयचरणे प्रविष्टवत्। अनेन भारतीययुगलेन प्रथमचरणे इंग्लैण्डदलस्य बेन लेन सीन वेंडी इत्यनयोः युगलं 21-13, 21-10 इत्यङ्कैः पराजितं। सात्विकचिरागयोः युगलम् अग्रिमचरणे जापानस्य अकीरा कोगा ताइची साइतो इत्येतौ विरुद्धं क्रीडयेत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।